ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 45 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे जरायाः जरसन्न्यतरस्याम् इति सूत्रस्य उदाहरणानि अस्माभिः साधितानि। तत्र च निर्जरशब्दः जरान्तः, तस्य जरान्तस्यापि जरसादेशो भवतु इति एतदर्थं तत्र पदाङ्गाधिकारे तस्य च तदन्तस्य च इति येन विधिस्तदन्तस्य इत्यस्याः परिभाषायाः अनुवादभूता परिभाषा एव अस्माभिः तत्र पठिता। तेन जरान्तस्य निर्जर इति शब्दस्य स्थाने अपि जरस् इति आदेशः भवति इति उक्तम्। ततश्च जरस आदेशः अनेकाल् इति कृत्वा अनेकाल्त्वात् समग्रस्य निर्जर इति शब्दस्य स्थाने स्यात् इत्याशङ्क्य तत्र परिभाषान्तरम् अस्माभिः पठितं निर्दिश्यमानस्य आदेशाः भवन्ति इति। तेन साक्षात् सूत्रे निर्दिष्टः यः शब्दः जरा इति तस्य स्थाने एव केवलस्य जरसिति आदेशो भवति। अतः तत्र निर्जर इत्यत्र जराशब्दः यः अथवा जरशब्दः तस्य स्थाने एव जरसादेशः भवति इति एतेन उक्तम्। पुनश्च तत्र निर्जरशब्दे तु जराशब्दः न श्रूयते। जर इति अकारान्तापन्नः शब्दः श्रूयमाणः वर्तते। सूत्रे तु जरस्य जरसन्न्यतरस्याम् इति नोक्तं, जरायाः जरसन्न्यतरस्याम् इत्युक्तं। तर्हि तत्र उक्तं सत्यं जर इति अन्ते श्रूयते निर्जरशब्दस्य, तस्य एक एव देशः खलु विकृतः ह्रस्वविधानेन। अतः एकदेशविकृतमनन्यवत्, नाम यदि कस्यचित् एकदेशः विकृतः भवति तर्हि सः कः यस्य एकदेशः विकृतः भवति, सः एकदेशविकारवान् अन्यवत् न भवति। सः यथा आसीत् तद्वदेव सः व्यवह्रियते मन्यते च। छिन्नपुच्छेषु निश्वत्वं तु भवत्येव। छिन्नपुच्छश्वा श्वैव भवति, नाम श्वा एव भवति, न तु अश्वः न च गर्दभः। अतः एकदेशविकृतमनन्यवति न्यायमाश्रित्य परिभाषा एव सापि प्रकृते जराशब्दद्वारा जरशब्दस्यापि ग्रहणम् अत्र भवति। नैव जरशब्दद्वारा जराशब्दस्यापि ग्रहणं भवति इति कृत्वा निर्जर इत्यस्मिन् शब्दे जर इत्यस्य जरसादेशः भवति। तेन अजादिषु विभक्तिषु परतः निर्जरसौ, निर्जरसः, निर्जरसा, निर्जरसे, निर्जरसः, निर्जरसोः, निर्जरसां, निर्जरसि, निर्जरसोः इत्यादीनि रूपाणि अपि भवन्ति। पक्षे तु रामवत् रूपाणि भवन्ति इति उक्तमेव। एतावत् पठित्वा ततः
तत्र यः सिद्धान्तः अस्माभिः पठितः नाम जरसादेशः आदौ भवतु वा इनादयः आदेशाः आदौ भवन्तु वा एवं खलु तत्र उक्तं प्रकृते परत्वात् जरसेव भवतु इति। यतः निर्जरसा निर्जरसौ निर्जरसा निर्जरसे इत्यादीनि रूपाणि एव तत्र अपेक्षितानि सन्ति। अतः तत्र मूले उक्तम् इनादीन् बाधित्वा परत्वात् जरस् इति। तस्मिन्नेव सन्दर्भे तत्र वृत्तिकारेण केषाञ्चन अन्येषाम् आचार्याणां मतम् इति केचिदित्युक्त्वा निर्जरसिनः निर्जरसात् इति इनाद्यादेशयुक्तान्यपि अपि च जरसादेशयुक्तान्यपि रूपाणि उभयथापि रूपाणि तेन तत्र साधितानि वर्तन्ते नाम दर्शितानि वर्तन्ते नाम इति केचित् नाम केषाञ्चन मतान्तरं तथा दर्शितं वर्तते। तत्रैव च तस्य नाम काशिकायाम् उक्तस्य मतस्य उपस्थापनं कया युक्त्या निर्जरसिनः इत्यादीनि रूपाणि उच्यमानानि सन्ति तस्याः युक्त्याः उपस्थापनम् अस्माभिः गतपाठे किञ्चित् क्रियमाणं च वर्तते। तत्र अस्माभिः गतपाठस्य अन्ते व्याख्यायाः काश्चन पङ्क्तयः पठिताः वृत्तिकृतात्वित्यादिना इतः पश्यामः पुनः विप्रतिषेधेन इत्यादि केचिदित्यन्तः वृत्तिग्रन्थः नाम मूले दीक्षितेन उक्तं पूर्वविप्रतिषेधेन इत्यतः आरभ्य तत्र इति केचित् इति एतावत्पर्यन्तः वृत्तिग्रन्थः भवति नाम साक्षात् वृत्तिग्रन्थस्य एव इमाः पङ्क्तयः अत्र स्वीकृताः वर्तन्ते। अग्रे कथयति न तु निर्जरसः इति केचित् इत्युक्तम् इत्यन्वयः नाम निर्जरसः इत्यादीनि रूपाणि तु न भवन्त्येव इति केचित् कथयन्ति इत्युक्तम्। समीचीनम्। अग्रे तर्हि तत्र उक्तं ननु इनादेशम् आदादेशं च परत्वात् बाधित्वा इनादेशः नाम आदादेशश्च टाङ् स्याः इति सूत्रं परत्वात् बाधित्वा जरसि कृते नाम आदौ जरसादेशो भवति कथयति अदन्तत्वाभावात् कथम् इनातौ स्याताम् इति अदन्तत्वाभावात् न अदन्तत्वमेव तस्य न सम्पद्यते अतः इनातौ कथं वा स्याताम् अपि च तत्र परशास्त्रं जरायाः जरसन्न्यदरस्याम् इति भवति इति वयं जानीमः। यतः सप्तमाध्यायस्य प्रथमे पादे हि तत् जरायाः जरसन्न्यदरस्याम् इति तु परशास्त्रं तु जरायाः जरसन्न्यदरस्याम् इति भवति टागझिङ्सामिनात्स्याः इत्यनेन इनादेशः आदादेशः ज्ञेर्यः वा एते तु सर्वेपि पूर्वशास्त्रत्वं भजन्ते सम्यक्। तर्हि तत्र आक्षिप्तं भोः परत्वात् यदि जरसत्र करिष्यते तर्हि कथं वा भवान् जरसादेशानन्तरम् इनादेशम् आदादेशं वा तृतीया एकवचने पञ्चमी एकवचने अथवा ज्ञेर्यः इत्यत्र यादेशः वा कथं वा भवतः कर्तुं शक्ष्यते यतोहि एतेभ्यः आदेशेभ्यः
अकारान्तं खलु अङ्गमपेक्षितम्, अकारान्तात् परतः एव टा इत्यस्य स्थाने इनादेशः भवति। एवमेव ङसि इत्यस्य स्थाने आदादेशः भवति इत्यादि। खलु इत्यत आह। तर्हि तत्र काशिकाकारस्य का युक्तिः अस्ति? सः कथम् अत्र जरसादेशमपि साधयति, इनाद्यादीन् आदेशान्नपि साधयति, तदस्माभिः इदानीम् अग्रे पठनीयं वर्तते। एतावान् भागः अस्माभिः गते पाठे पठितः। अयञ्च तत्र 45 पाठः अजन्तपुल्लिङ्गप्रकरणस्यास्य सम्पन्नः आसीत्। अधुना तावत् अजन्तपुल्लिङ्गप्रकरणस्यास्य 46 पाठः अग्रे भवति तत्र आरब्धः। आम्, तर्हि पश्यन्तु किं कथयति। व्याख्याता क्व इङ्गितं करोति पूर्वविप्रतिषेधेन इति। मूले पूर्वविप्रतिषेधेन इनातोः कृतयोः इति। अस्य व्याख्यानं करोति। एतावतः एव पङ्क्त्याः व्याख्यानं करोति। तत्र पश्यन्तु। विप्रतिषेधे पूर्वस्य प्रवृत्तिः यत्र बोध्यते तत् पूर्वविप्रतिषेधम् इति। एतावता अस्माभिः किं पठितं पूर्वं? मनोरथ इत्यादि रूपसाधनवेलायां विप्रतिषेधे परं कार्यम् इति खलु पठितं। तुल्यबलविरोधः तत्र विप्रतिषेधः नाम विप्रतिषेधशब्दस्य अर्थोऽपि पठितः। विप्रतिषेधो नाम तुल्यबलविरोधः इति। एवं खलु। तर्हि तत्र तुल्यबलविरोधे सति परं कार्यं भवति। नाम शास्त्रद्वये 8 अध्यायाः क्रमे परतः यत् शास्त्रं भवति तस्य शास्त्रस्य प्रवृत्तिर्भवति इत्येवं खलु। परन्तु तत्र विप्रतिषेधे परं कार्यम् इत्यनेन सूत्रेण पूर्वस्यापि प्रवृत्तिः भवति। तुल्यबलविरोधे सति पूर्वस्यापि प्रवृत्तिः भवति इति अयं विषयः एतावता न श्रुतः स्यात्। प्रथमतया कदाचित् श्रूयमाणः स्यात्। तथा बुद्धौ संस्थाप्य अग्रे गन्तव्यं। किं कथयति पश्यन्तु। पूर्वविप्रतिषेधेन पूर्वस्य प्रवृत्तिः यत्र बोध्यते। अस्माभिः तु तत्र प्रतिषेधे सति परस्य एव खलु प्रवृत्तिः बोधिता। विप्रतिषेधे परस्य एव बलीयस्त्वं भवति इति उच्यते। अत्र किम् उच्यते? विप्रतिषेधे पूर्वस्य प्रवृत्तिः यत्र बोध्यते तत् पूर्वविप्रतिषेधम्। तदपि केन? विप्रतिषेधे परं कार्यम् इति सूत्रेण इति सूत्रं तेन इत्यर्थः। वा न वा? परन्तु तथा कथं भवति भोः? नाम अत्र वृत्तिकारः किं कुर्वन्नस्ति? सः परशास्त्रं किं? जरसादेशविधायकं, जरायाः जरसन्यतरस्य। पूर्वशास्त्रं किं? टाङ्सि सामिनात्स्याः इति इनादयः इनादि आदेशविधायकानि शास्त्राणि। तर्हि सः किं करोति? सः उभयोः प्राप्तौ सत्यां विप्रतिषेधे परं कार्यम् इत्यनेन पूर्वशास्त्रस्य टाङ्सि सामिनात्स्याः इत्यस्य प्रवृत्तिं कारयति। तथापि भवति वा इति भवताम् इदानीं जिज्ञासा वृद्धा स्यात्। इत्येतत् भवति। विप्रतिषेधे परं कार्यम् इत्यनेन एव भवति। काशिकाकारः एव तथा करोति इति नास्ति। तथा सिद्धान्तः अस्ति। कः अस्ति सिद्धान्तः? तदग्रे ज्ञास्यते अधुना। कथयति? तत्र परशब्दस्य इष्टवाचित्वम् आश्रित्य
विप्रतिषेधे क्वचित् पूर्वस्य कार्यस्य प्रवृत्त्यभ्युपगमेन इति यावत् इति। भाष्यकारेण विप्रतिषेधे परं कार्यम् इत्यस्मिन् सूत्रे परम् इत्यस्य इष्टवाचित्वम् उक्तं वर्तते। नाम तत्र परम् इत्यस्य अयं नार्थः यत् अष्टाध्याय्यां सूत्रक्रमे परतः यत् भवति, अनन्तरं यत् भवति, पूर्वापेक्षया अनन्तरं यद् भवति अथवा पूर्वापेक्षया परं यद् भवति तद् अत्र परशब्देन न गृह्यते। क्व विप्रतिषेधे परं कार्यम् इत्यत्र। तर्हि कः अर्थः तस्य परशब्दस्य इति चेत् परशब्दस्य तत्र अर्थः कृतः वर्तते भाष्यकारेण शास्त्रापेक्षया। कः अर्थः? अभीष्टवाचित्वं तस्य वर्तते। अभीष्टवाचकः एषः परम् इति शब्दः विप्रतिषेधे परं कार्यम् इत्यत्र वर्तते। कोऽर्थः अभीष्टवाचकत्वम् इति चेत् यत्र पूर्वपरयोः शास्त्रयोः परशास्त्रेण लक्ष्यसिद्धिः जायमाना वर्तते। लक्ष्यं नाम प्रयोगः। तत्र परशब्दस्य तत्र परशास्त्रस्य बलीयस्त्वं विप्रतिषेधे परं कार्यम् इत्यनेन वक्ष्यते भवति। यत्र पूर्वोत्तरशास्त्राभ्याम् अथवा पूर्वपरशास्त्राभ्यां यत् पूर्वशास्त्रं वर्तते तेन पूर्वशास्त्रेण यदि लक्ष्यसिद्धिः जायमाना वर्तते तर्हि तस्य प्रवृत्तिः बलीयस्त्वं भजते इत्यपि अस्ति। तच्च प्रयोगं दृष्ट्वा अभीष्टं किम्? अभीष्टा सिद्धिः का? यदि परशास्त्रेण तत्र अनिष्टता जायमाना वर्तते तर्हि परशास्त्रस्य बलीयस्त्वं न पूर्वशास्त्रस्य एव बलीयस्त्वं तत्र मन्यते वा। एवं खलु। यदि परशास्त्रस्य एव प्रवृत्त्या इष्टसिद्धिः जायमाना वर्तते तर्हि परशास्त्रस्य एव बलीयस्त्वं भवति इति तत्र महाभाष्यकारेण स्वयमेव परम् इति शब्दस्य इष्टवाचित्वम् अङ्गीकृतं वर्तते महाभाष्ये। बहूनि कार्याणि च तथा साध्यन्ते अपि। तर्हि काशिकाकारः अपि किं कुर्वन्नस्ति अत्र? सः अपि अन्येषां मतं पुरस्कृत्य नाम अन्यैः एवं रीत्या युक्तिः प्रदर्शिता वर्तते अन्यैः कैश्चिदाचार्यैः। ते किं कुर्वन्ति नाम तदेव प्रकृते पूर्वशास्त्रं वर्तते नागसिंहसामिनाथस्याः इति। विप्रतिषेधत्वेन तस्य बलीयस्त्वम् उभयोः शास्त्रयोः ते स्वीकुर्वन्ति। जरसादेशात् प्राग् इनादेशः आदादेशः इति भवतु इति ते वदन्ति। सति इनादेशे आदादेशे च अजादिविभक्तिपरकत्वं तु भवत्येव। यतः इन इत्यस्य आदौ इकारः वर्तते, आत् इत्यस्य आदौ अपि स्वरः आ इति वर्तते। स्थानिवद्भावेन विभक्तिधर्मः तयोः सङ्क्रान्तः भवत्येव, अतिदिष्टः भवत्येव। अतः इनादेशयोः तत्र आदौ कृतयोः ततः परं विप्रतिषेधं पूर्वविप्रतिषेधेन जरसादेशे सति निर्जरस् इन निर्जरसिन निर्जरस् आत् निर्जरसात् इति एवं रीत्या रूपाणि भवन्ति इति तैरुच्यते। तदेव पश्यन्तु पुनः अत्र व्याख्यातारं तत्र परशब्दस्य इष्टवाचित्वमाश्रित्य इदमुक्तमेव। नाम प्रयोगं दृष्ट्वा भवति परस्य बलीयस्त्वं ग्राह्यं क्व च पूर्वस्य बलीयस्त्वं ग्राह्यं।
कथयति विप्रतिषेधे क्वचित् पूर्वस्य कार्यस्य प्रवृत्ति अभ्युपगमेन, नाम पूर्वस्य कार्यस्य प्रवृत्तेः अभ्युपगमः अवगमनं भवति। तदेदं सर्वं विप्रतिषेधः परं कार्यम् इत्यादिषु महाभाष्यकारेण स्वयं स्पष्टः विषयः कृतः वर्तते, प्रसिद्धः विषयः वर्तते। अग्रे वयं पूर्वविप्रतिषेधेन बहूनि कार्याणि साधयिष्यामः, बहूनि उदाहरणानि साधयिष्यामः। अतः लक्ष्यं दृष्ट्वा लक्ष्ये लक्षणं खलु व्याकरणं भवति, लक्ष्यार्थं व्याकरणम् अस्ति। अतः यथा लक्ष्यं यथा प्रयोगाः वैदिकाः लौकिकाः वा तदनुगुणं व्याकरणं प्रवर्तते। अतः तत्र परन्तु तदेव शिष्टप्रयोगः अपेक्षितः, प्रयोगपरिपाटी अपेक्षिता। यः कोऽपि यत्किमपि विचिन्त्य यत्किमपि साधयितुं व्याकरणस्य दुरुपयोगं न कर्तुं शक्नोति। तदर्थं ऋषिभिः अतीव सुदृढतया नियमाः निबद्धाः उपनिबद्धाः वर्तन्ते। समीचीनम्। अग्रे कथयति, ननु इनातोः कृतयोः कथं जरसादेशः सन्निपातपरिभाषाविरोधः। सन्निपातपरिभाषा पठिता अस्ति अस्माभिः। सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य, एवं खलु। यदा इनादेशः कृतः टास्थाने, आदादेशः कृतः टास्थाने, ततः परं जरसादेशः कथं वा भवितुमर्हति। यथा अदन्तमङ्गमाश्रित्य अदन्ताङ्गरूपं सन्निपातम् आश्रित्य इनादेशः उत्पन्नः भवति, आदादेशश्च उत्पन्नः भवति, वा न वा। तर्हि तत्र यस्य सकाशात् उत्पन्नः तस्यैव विघातकः एषः इनादेशः अथवा आदादेशः कथं कारणं भवितुमर्हति, कथं निमित्तं भवितुमर्हति, न खलु भवितुमर्हति। यथा अस्माभिः शतानि सहस्राणि इत्यादिषु पूर्वं पठितं तद्वत्, वा न वा। सन्निपातपरिभाषायाः विरोधः खलु भवति इत्यत आह। तर्हि तदर्थमपि कथयति तत्र काशिकायां। किं मूले पश्यन्तु, सन्निपातपरिभाषायाः अनित्यत्वमाश्रित्य इति। मूले पश्यन्तः सन्ति खलु, सन्निपातपरिभाषायाः अनित्यत्वमाश्रित्य, सा च परिभाषा अनित्या वर्तते इति पूर्वमस्माभिः प्रतिपाद्य आगतं खलु। कष्टायक्रमणे इति निर्देशात् ज्ञापकात् कथयति अनित्यत्वमाश्रित्य जरसि कृते, नाम एषः इन एषः च आत् इति यः आदेशः सः रामाय इत्यादिवत् अत्रापि यथा तत्र यादेशः निमित्तभूतः भवति मकारोत्तरवर्तिनः अकारस्य नाशस्य, तद्वत् अत्रापि इनादेशः आदादेशो वा जर इत्यस्य जरसरूपत्वेन यः विनाशः जायमानः वर्तते, जर इति तु न स्थितः खलु, तथा जरस् इति आगतः खलु। जर इति नास्ति चेत् तस्य विनाशः एव खलु सः। अतः जरसादेशेन विनाशं कर्तुं निमित्तं भवति एषः इन एषः आत् इति कथयति काशिकाकारः, एवं खलु। तदेव पश्यन्तु अग्रे व्याख्याता किं कथयति, तथेति तथा इत्यतः पुनः पश्यामः। मूले पश्यन्तु, निर्जरसिनः निर्जरसात् इति रूपे न तु निर्जरसः इति केचित् इत्युक्तं, नाम निर्जरसा निर्जरसः इति तु न भवति इति केचित् कथयन्ति इत्युक्तं तत्र काशिकायां। तथेति तथा मूले पङ्क्तिं पश्यन्तु, तथा भिसि निर्जरसैः इति रूपान्तरमुक्तं। भिसि भिसः ऐसादेशः आदौ तत्र क्रियते, तदनन्तरं
तत्र जरसादेशः निर्जरैः इति अस्माभिः प्रतिपादितं खलु, परन्तु तत्रापि जरसादेशो भवति। निर्जरसैः इति रूपान्तरम् उक्तं। तद् व्याख्याता कथयति भिस ऐसादेशे जरसादेशाभावपक्षे, नाम जरसादेशः यस्मिन् पक्षे न भवति, निर्जरैः इति रूपं तत्तु अस्माभिः प्रतिपादितं। सन्निपातपरिभाषायाः अनित्यत्वात् जरसीकृते तु निर्जरसैः इति रूपान्तरम् उक्तम् इत्यर्थः। एवं खलु? तत्रापि निर्जरसैः इति एकं रूपम् इतोपि भवति। तदेव सन्निपातपरिभाषायाः अनित्यत्वादेव। अस्माभिः तु पूर्वं सन्निपातपरिभाषायाः प्रवृत्त्या निर्जरसैः इति रूपं न भवति, निर्जरैः इत्येव रूपं भवति इत्येव खलु प्रतिपादितम्। परन्तु न, तत्र सन्निपातपरिभाषा न, तत्रापि सन्निपातपरिभाषा न प्रवर्तते अनित्यत्वात्। रूपान्तरं नाम नाम निर्जरसैः इत्यपि अन्यद् रूपमेकं भवति इति तत्र प्रतिपादितम्। एवं खलु? तदनुसारी इति मूले पश्यन्तु। तदनुसारिभिश्च व्याख्याता कथयति तदनुसारिभिः नाम कैः इति कथयति। नाम निर्जरसिन इत्यादिरूपं यैः उक्तं तदनुसारिभिः इत्यर्थः। निर्जरसिनः इत्यादीनि रूपाणि भवन्ति इति ये उक्तवन्तः तदनुसारिभिः अग्रे उच्यते। नाम ये ते प्रतिपादितवन्तः ते जनाः षष्ठ्येकवचने मूले पश्यन्तु। षष्ठ्येकवचने निर्जरस्य इत्येव रूपम् इति स्वीकृतं खलु? निर्जरस्य इत्येवेति व्याख्यातारं पश्यन्तु। नाम पूर्वविप्रतिषेधेन स्यादेशे कृते अजादिविभक्त्यभावात् न जरस् खलु? पूर्वविप्रतिषेधः नाम इदानीं टाङ्सिंसामिनात् स्याः तेनैव खलु स्यादेशोऽभिक्रियते। अतः पूर्वविप्रतिषेधेन स एव आदौ प्रवर्तते न सः स्थाने। तर्हि निर्जरस्य इत्यवस्थायाम् अधुना अजादिविभक्तिपरकत्वं नास्ति इति कृत्वा जरसादेशः न भवति। अतः तैः षष्ठीविभक्तेः एकवचने निर्जरस्य इत्येव रूपं तत्र स्वीकृतम्। पूर्वप्रतिषेधेन स्यादेशे कृते अजादिविभक्त्यभावान् न जरस्। अग्रे कथयति इनातोः पूर्वप्रतिषेधे आश्रिते सति एकसूत्रोपात्तत्वात् स्यादेशविषये अपि पूर्वविप्रतिषेधः आश्रयितुमुचितः। नाम इनादेशः अस्ति, आदादेशः अस्ति, स्यादेशश्च अस्ति। एते त्रयोऽपि आदेशाः एकस्मिन्नेव सूत्रे उपात्ताः वर्तन्ते खलु, गृहीताः वर्तन्ते खलु, नाम एकेनैव सूत्रेण विधीयन्ते खलु। टाङ्सिंसामिनात् स्याः इत्यनेन एकेनैव सूत्रेण विधीयन्ते खलु। अतः नाम अस्याः पङ्क्तेः आशयं वदन्नस्मि। अतः यथा इनादेशः आदादेशश्च पूर्वविप्रतिषेधेन आदौ विहितः जरसादेशापेक्षया, तद्वत् तेनैव सूत्रेण विधीयमानः स्यादेशोऽपि पूर्वविप्रतिषेधेन पूर्वमेव खलु विधेयः वा न? पूर्वप्रतिषेधेन स्यादेशे कृते अजादिविभक्त्यभावान् न जरस्। ततः तदेव इनातोः पूर्वप्रतिषेधे आश्रिते सति नाम इनादेशविषये आदादेशविषये च पूर्वविप्रतिषेधः आश्रितः एव खलु। आश्रिते सति एकसूत्रोपात्तत्वात् नाम एकस्मिन्नेव सूत्रे ते त्रयोऽपि आदेशाः उपात्ताः गृहीताः वर्तन्ते। स्यादेशविषये अपि, तर्हि स्यादेशस्य सन्दर्भे अपि स्यादेशस्य विषये अपि पूर्वविप्रतिषेधः
आश्रयितुम् उचितः, नाम पूर्वप्रतिषेधः एव आश्रयितुं तत्र समुचितः इति ते कथयन्ति के तदनुसारिणः के यैः निर्जरसिनः निरजरसात् इत्येवं रीत्या आदेशद्वयेनापि यानि इमानि रूपाणि साधितानि वर्तन्ते। अस्माभिः तु तथा न साधितानि, अस्माभिः निरजरसः इत्यादीनि एव साधितानि वर्तन्ते, अस्माभिः नाम दीक्षितैः। सम्यक् कथयति अतो न निर्जरस्य इत्येकमेव रूपम्। नैव, अतो न इति नास्ति, अतः निर्जरस्य इत्येकमेव रूपं, न तु निर्जरसः इत्यपि भावः। तर्हि निर्जरस्य इति रामस्य इति वदेव एकमेव रूपं भवति, निर्जरसः इति तु न भवति इति भावः। सम्यक् एतावता तेषां तदेव उक्तं खलु मूले एतावत् पर्यन्तं। तदनुसारिभिश्च षष्ठ्येकवचने निर्जरस्य इत्येव रूपमिति स्वीकृतं, तैरङ्गीकृतम् इति एतावदुक्त्वा ततः खण्डयति एतच्च भाष्यविरुद्धम्। नाम वृत्तिकृदुत्प्रेक्षितं केषाञ्चन मतं कथयन्नस्ति, तदनुसारिमतञ्च इत्यर्थः। भाष्यविरुद्धं नाम इदं भाष्यविरुद्धं वर्तते। भाष्ये एतादृशः यः कोऽपि प्रसङ्गः नास्ति, स्वयं कल्पितं वर्तते इति उच्यते। इदानीं भाष्यविरोधोऽपि कुतः तत्सर्वम् अग्रे प्रतिपादयिष्यते। अपि च वृत्तिकृता उत्प्रेक्षितं नाम अत्र अनवधानं कृतम्। वृत्तिकर्तुः अनवधानं न वक्तुं शक्यते। उत्प्रेक्षा नाम अस्य अनवधानम् इत्यपि खलु एकः अर्थः भवति। तेन तु केषाञ्चन मतम् उपस्थापितं खलु इति केचित् वा न वा आम्, केचित् नाम इदानीं सर्वदा अन्यमतोपस्थापनं सर्वदापि क्रियते एव खलु। शास्त्राणां तत्र प्रतिपादनस्य अवगमनस्य परिपाटी एषा भवत्येव खलु। मतान्तरम् उपस्थाप्य तत्र युक्तिः अस्ति चेत् वयं पश्यामः, आम् इदं ग्राह्यं। युक्तिर्नास्ति चेत् वयं वदामः, आम् इदं त्याज्यं, नैव ग्राह्यम्। काशिकाकारेण इदं न ग्राह्यम् इति न उक्तं, परन्तु केचित् कथयन्ति इति उक्तं। तर्हि केचित् नाम अन्ये कथयन्ति, तर्हि तेन इदं मदीयम् एव मतम् इति तु सर्वात्मना न कथितं खलु। इति केचन अन्ये कथयन्ति इति खलु कथितम्। परन्तु अन्यैरपि यद् इदम् उक्तं तदपि भाष्यविरुद्धम्। अस्माकं वैयाकरणानां तु सिद्धान्तः, वयं तु भाष्यात् बहिः न गच्छामः। नव्यप्रपञ्चे तु साक्षात् उच्यते, अथवा कैयटादिभ्यः आरभ्य यथोत्तरं मुनीनां प्रामाण्यम् अन्तिमं प्रमाणं वयं भाष्यकारस्य पतञ्जलेः स्वीकुर्मः। तेन यदुक्तं यथा उक्तं तद् अस्माभिरङ्गीक्रियते। भाष्ये तादृशी चर्चा नास्ति। पूर्वविप्रतिषेधमाश्रित्य निरजरसिनः निरजरसात् इत्यादीनि रूपाणि भाष्ये न ध्वनितानि, तत्र नोक्तानि। अयं सिद्धान्तः अथवा एतेषां प्रयोगाणाम् एव तत्र अपेक्षा भवति। निरजरसः इत्यादीनि रूपाणि न भवन्ति इति एतादृशः भाष्यस्य अभिप्रायः नास्ति।
समीचीनम्। इति एतावदुक्त्वा मूले तु विषयः समापितः भवति ग्रन्थकारेण। सम्यक्। एतावत् भवद्भिः मूलं यदि अवगतं तर्हि तत्पर्याप्तम् अस्ति। परन्तु भाष्येऽपि कथं विरोधः इति यदि अवगन्तव्यं तर्हि अधुना अग्रे व्याख्यायां बुद्धिः कर्तव्या। यद्यपि भाष्येऽपि विरोधः कथम् इति अत्र मूले न चर्चितः, उद्ग्रन्थे चर्चितः स्यात्, परन्तु उद्ग्रन्थे अपि नाम भाष्यस्य विरोधः कथं भवति इति प्रौढमनोरमायां वा शेखरादिषु ग्रन्थेषु वा यथा प्रतिपादितं वर्तते तद् अस्माकं कृते व्याख्याता अत्रैव कथयन् अस्ति। सरलैः शब्दैः एव महाभाष्यमपि ग्राहयन् अस्ति। यथा एतच्च भाष्यविरुद्धम् इति यदुक्तं, इदं भाष्ये नास्ति इति यदुक्तं, कथं भाष्यविरुद्धम् इदं वर्तते इति वयम् अपि तावता न खलु ज्ञातुं शक्नुमः यावत्पर्यन्तं तत्र वयं स्वयं न पश्येम यद् भाष्ये कुतः विरोधः जायते एतादृशसिद्धान्तप्रतिपादनस्य प्रकृते पूर्वविप्रतिषेधस्वीकारेण यानि रूपाणि कैश्चित् साध्यमानानि वर्तन्ते, निरजरसिनः निरजरसात् इत्यादीनि, तानि कुतः दुष्यन्ते नाम तेषां तानि अनिष्टानि इति कुतः उच्यते, कथं भाष्यविरोधः भवति, तत्तु भाष्यस्य यदा स्वयं वयं भाष्यं द्रक्ष्यामः तदा एव तत्र स्पष्टता अर्हति भवितुम्। अतः तत्र भाष्ये कथं विरोधः इति अग्रे कैश्चित् विवरणैः अस्माभिः अधुना पठ्यते। अतः इतः अग्रे यावच्छक्यं भवन्तः यथा सामर्थ्यं शृण्वन्तु, अवगन्तुं च यत्नं कुर्वन्तु। नापि अवगतः विषयः यदि तर्हि मूले एतावत्पर्यन्तं यदवगतं तावदपि सद्यः एतद् ग्रन्थानुसारं पर्याप्तम् अस्तु। कथयति अग्रे, टाङ्गसिंहसामिनात्स्याः इत्यत्र नादेशः एव विधेयः। इकारोच्चारणं मास्तु। तत्र भाष्यस्य विषयं कथयन् अस्ति, नाम भाष्ये कथम् उक्तं, टाङ्गसिंहसामिनात्स्याः इत्यनेन नादेश एव विधेयः। भाष्यविरोधः कथं भवति इत्यत्र सूक्ष्मतया बुद्धिः कर्तव्या भवति, भाष्यस्य पङ्क्तीनाम् अवगमनं कर्तव्यं भवति। तत्र किमुच्यते, टाङ्गसिंहसामिनात्स्याः इत्यत्र नादेश एव विधेयः, तेन इनादेशः खलु उच्यते। क्व? तृतीयाविभक्तेः एकवचनस्य स्थाने। तत् किं? टा इति विभक्तिः, तस्याः स्थाने इनादेशः वस्तुतः सूत्रकारेण उच्यते, परन्तु भाष्ये कः पक्षः उत्थाप्यते, नादेश एव वक्तव्यः। अर्थात् इन इति न इत्येव वक्तव्यः आदेशः, विधेयः। तत्र अपि च किम् उक्तम्, इकारोच्चारणं मास्तु। इन इति आदेशे इकारस्य उच्चारणं मास्तु, न इत्येव वक्तव्यम्। टाङ्गसिंहसां नात्स्याः, न इत्येव वक्तव्यम्। अस्तु, तथा नाम यथा पूर्वमुक्तं तद्वत् अदादेश एव विधेयः, न तु दीर्घः आत्। आदादेशविषये किं कथयति तत्र भाष्ये, अदादेशः एव कर्तव्यः, आदादेशः न। सूत्रेण वस्तुतः अस्माभिः सूत्रकारेण वस्तुतः किमुक्तं, टाङ्गसिंहसामिनात्स्याः इत्यनेन ङसि स्थाने कः आदेशः? आत् इति। परन्तु तत्र किमुक्तम्, अदादेशः एव विधेयः।
न तु दीर्घः, नाम दीर्घयुक्तः आत् इति आदेशः न विधेयः। एवं खलु? तर्हि जिज्ञासा जायेत, इनादेशः एव यदि नास्ति, यादादेशः एव च यदि नास्ति, तर्हि कथं तत्र रामेण रामात् इत्यादीनां रूपाणां सिद्धिः स्यात्? कथयति रामेण इत्यत्र एकारस्तु योगविभागात् भवति। नाम वयं किं कुर्मः, इनादेशे सति अस्माभिः किं कृतं, राम इन, एवं खलु? तत्र गुणं खलु तदनन्तरं कुर्मः, रामेण ततः णत्वं रामेण इति खलु सिद्ध्यति। इदानीम् इनादेशः यदि नास्ति इति उच्यमानं वर्तते, नादेशः एव अस्ति इति कथयति, तर्हि नादेशे सति एकारः कथम् आगमिष्यति? रामन इति भविष्यति, अनन्तरं णत्वं रामण इति अनिष्टं रूपं भविष्यति। रामेण इति अपेक्षितं गुणलब्धः यः, नाम गुणेन लब्धः यः एकारः, सः कथं लप्स्यते वा न वा? तर्हि तत्र कथयति रामेण इत्यत्र एकारस्तु योगविभागात् भवति, नाम योगविभागात् भवति। कः सः योगविभागः इत्येतत् वक्ष्यते अग्रे। आम्, आदादेशे तु प्रायः चिन्ता नास्ति वा न वा? आत् इत्यस्य स्थाने अदादेशः कृतश्चेदपि राम अत् सवर्णदीर्घः पश्चात् कर्तव्यः, तावदेव। रामात् सिद्ध्यति। आदादेशस्य का वा अपेक्षा इति सद्यः भवतु। परन्तु इनादेशः यदि नास्ति, केवलः न इत्येव आदेशः वर्तते, तर्हि तु तत्र गुणेन लब्धः यः एकारः, सः न लभ्यमानः वर्तते। आदादेशपक्षे तु अस्तु, अदादेशः एव कृतः, तथापि सवर्णदीर्घेण तत्र रामात् इति सिद्ध्यति, राम अत् रामात्। परन्तु अत्र समस्या अस्ति, तत्र समाधानं तर्हि उच्यते किं, रामेण इत्यत्र एकारस्तु योगविभागात् भवति। कोऽसौ योगविभागः? योगः नाम सूत्रं, विभागः नाम तस्य पृथक्करणं। कथयति तथा हि बहुवचने झल्येत् ओसि च आङि चापः सम्बुद्धौ च इति सूत्रक्रमः। एवं रीत्या सूत्राणि वर्तन्ते अष्टाध्याय्यां। तत्र आङ् इति योगविभागः क्रियते। आङीति, आङि चापः इत्यत्र आगत्य आङि इति एकं सूत्रं कर्तव्यं, चापः इति अन्यत् सूत्रं कर्तव्यम्। अतः एकारः स्यात् आङि इति प्रथमस्य सूत्रस्य अर्थः कर्तव्यः। तत्र बहुवचने झल्येत् इत्यस्मात् सूत्रात् एत् इति इत्यस्य अनुवर्तनं भविष्यति। आङ् इति प्राचां टा इत्यस्य संज्ञा भवति, आङि चापः इत्यत्र वक्ष्यते। आङ्गोनास्त्रियाम् इत्यत्रापि वक्ष्यते, हरिणा नैव, आङ्गोनास्त्रियाम् इत्यत्रैव वक्ष्यते, हरिणा इत्यादीनां रूपाणां सिद्धिवेलायां वक्ष्यते। एवं खलु? तर्हि आङ् इति टा इत्यस्य नाम भवति, अर्थात् आङि अर्थात् टा प्रत्यये परतः इत्यर्थः। अत्र आङ् इति उपसर्गः अस्ति इति न चिन्तयन्तु, अग्रे वक्ष्यते। एवं तर्हि अत्र नाम राम न इत्यवस्थायाम् एत्वस्य उपायः उच्यमानः वर्तते। आङि चापः इत्यस्य सूत्रस्य सूत्रद्वयं कुर्मः। आङि इति एकं सूत्रं, चापः इति अपरं सूत्रम्। आङि इति एकं सूत्रं यद् वर्तते तस्य कः अर्थः? अतः एकारः स्यात् आङि, नाम अकारस्य, अतः नाम अकारस्य, तपरकरणम् अस्ति, अकारस्य एकारः भवति आङि। अतः इत्यस्यापि अनुवर्तनं सूत्रान्तरात् भविष्यति।
नाम टा प्रत्ययः यदा परतः भवति तदा तस्मात् पूर्वं विद्यमानस्य अकारस्य एकारः भवति इति। ततः राम न न इति कस्य स्थाने आदेशः कृतः वर्तते? टा स्थाने, नाम अस्मिन् पक्षे। इनादेशः न, नादेशः एव, न इति अकारान्तः आदेशः एव इत्यस्मिन् पक्षे। तस्मिन् स्थानिवद्भावेन टाधर्मः अस्ति एव। अतः तादृशे आङि परतः एकारादेशः भविष्यत्येव। राम ए, रामे न, रामेण ततः णत्वे सति रामेण इति रूपं सिद्ध्यत्येव खलु। अग्रे कथयति आपः सम्बुद्धौ चेति अन्यो योगः। नाम आपः इति भिन्नम् अन्यत् सूत्रं कुर्मः, सम्बुद्धौ च इति अन्यत् सूत्रं कुर्मः। तर्हि अर्थः कः? नैव, आपः सम्बुद्धौ च इति एकमेव अन्यत् सूत्रं कुर्मः। तर्हि तस्य अर्थः कः? आपः एकारः स्यात्, सम्बुद्धौ आङि ओसि च, तत्र ओसि च इत्यस्मात् ओसि इत्यस्यापि अनुवर्तनं भविष्यति। तर्हि कः अर्थः तत्र ग्राह्यः? आपः एकारः स्यात्, एवं खलु। आप नाम प्रत्ययस्य आप यः अवशिष्यते, एकारः स्यात्। टाप् चाप् डाप् इत्येतेषाम् आप खलु अवशिष्यते, सः एकारः स्यात्। नाम एत्वं भवति कदा? सम्बुद्धौ, यदा सम्बुद्धिः परतः भवति, यदा आङि यदा परतः भवति, अर्थात् टा। ओसि यदा ओस् प्रत्ययः अर्थात् षष्ठीविभक्तेः द्विवचनं, सप्तमीविभक्तेः च द्विवचनं यदा परतः भवति, तेन किं? क्रमशः उदाहरणानि अपि ददाति। नाम द्वितीयं सूत्रं यत् कृतं तस्य द्वितीयस्य सूत्रस्य उदाहरणमपि ददाति। कस्य द्वितीयस्य सूत्रस्य? आपः सम्बुद्धौ च, यथा आङि चापः इति खलु विभक्तम्। अतः तर्हि सम्बुद्धौ परतः हे रमे, रमा इत्यत्र चाप् इत्यत्र आप भवति। आप अर्थात् आकारान्तः सः। आ कुतः आगतः? प्रत्ययाद् आगतः। सः कः? टाप्, तस्य आ अवशिष्यते। तस्य एत्वं भवति केन? आपः सम्बुद्धौ च, सम्बुद्धेः उदाहरणमिदं सम्पन्नं हे रमे इति भवति। तथा सम्बुद्धिलोपः भवति। तृतीया विभक्तेः एकवचने रमया, रमा टा, टा अर्थात् आङ्। रमा इत्यत्र आकारस्य एत्वं, रमे आ, अयादेशः एचो यवायावः, रमय आ, रमया इति सिद्ध्यति। ओसि परतः रमयोः इति सिद्ध्यति। रमा ओस् एत्वं, रमे ओस् अयादेशः, रमय ओस् रमयोस्, सस्य ऋत्विसर्गे सति रमयोः इति च रूपं सिद्ध्यति। एवं खलु। तर्हि योगविभागबलात् वयं रामेण इति रूपमपि साधयिष्यामः, इनादेशस्य अपेक्षा नास्ति। अपि च योगविभागः अपि कस्य? योगः नाम सूत्रं, विभागः नाम पृथक्करणं। योगविभागोऽपि इष्टसिद्ध्यर्थपरकः इति अग्रे पठिष्यते, समासेषु मूले एव पठिष्यते। परन्तु योगविभागः अपि महाभाष्यकारेण सूचिता काचित् युक्तिः वर्तते। अभीष्टानां प्रयोगाणां सिद्ध्यर्थं। समीचीनं। तर्हि रामेण इत्यत्र एत्वमपि सिद्धम्। अपि च हे रमे, हे रमया, हे रमे, रमया, रमयोः इत्येतेषु रूपेषु च अपि एत्वं सिद्धम्। अग्रे कथयति ङसेः अदादेशे अकारोच्चारणसामर्थ्यात्। इदानीम् आदादेशपक्षे अपि तत्र काचित् विप्रतिपत्तिः उच्यते। आदौ पूर्वपक्षिणः तस्य निरासः क्रियते। सर्वादौ तु आदपेक्षया अद् इति कुतः वक्तव्यम् इति चेत् लाघवं भवति।
एकमात्रायाः लाघवं भवति। वैयाकरणानां विषये तु उच्यते अर्धमात्रालाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति। लाघवप्रियाः भवन्ति वैयाकरणाः। समीचीनम्। तर्हि तत्र अदादेशः कुतः न आदादेशः कुतो न अदादेशः एव कुतः इति चेत् लाघवं भवति। परन्तु तत्र दोषः अस्ति कश्चन। अतो गुणे इत्यनेन पररूपं प्राप्नोति। अकारात् अपदान्तात् परतः गुणवर्णः यदि भवति तदा पूर्वपरयोस्थाने पररूपम् एकादेशः भवति। अतः अत्र राम इत्यत्र यः अकारः ततः च परतः यः अत् इति आदेशस्य अकारः तयोः द्वयोः स्थाने अ इत्येव आदेशः स्यात् वा न वा? रामत् इति स्यात्, रामात् इति न स्यात्। तर्हि तत्र कथयति ङसेः अदादेशे अकारोच्चारणसामर्थ्यात् अतो गुणे इति न पररूपम् खलु। तत्र अकारोच्चारणसामर्थ्यात् पररूपं न भविष्यति, अपि तु सवर्णदीर्घः भविष्यति। राम अत् रामात्। सम्यक्। उच्चारणसामर्थ्यात् कुतः नाम पररूपमेव यदि अपेक्षितं तर्हि अदादेशोऽपि कुतः वक्तव्यः? त् केवलः कः आदेशः वक्तव्यः? त्। यदि पररूपानन्तरम् अकारः एव यदि लक्ष्येऽपि अपेक्षितः, रामत् इत्येव यदि रूपम् अपेक्षितं तर्हि अदादेशोऽपि कुतः वक्तव्यः? त् इति आदेशः एव वक्तव्यः। व्यञ्जनरूपं रूपः त वर्णः रामत् इति सेत्स्यति। परन्तु रामत् इति प्रयोगः न अपेक्षितः खलु, रामात् इत्येव अपेक्षितः खलु। अतः पररूपमेव अत्र इष्टं नास्ति। तर्हि अत् इत्यत्र यः अकारः अस्ति तस्य उच्चारणसामर्थ्यात् पररूपं न भवति। यथा रामत् इति रूपं तु नापेक्षितम्, अपेक्षितं रामात्। अतः उच्चारणसामर्थ्यात् ज्ञायते अत्र पररूपं न, अत्र सवर्णदीर्घः एव अपेक्षितः। तदेव उक्तवान् ङसेः अदादेशे अकारोच्चारणसामर्थ्यात् अतो गुणे इति न पररूपम् इत्यादि टाङ्गसिंहसाम् इति सूत्रे भाष्ये स्थितम्। टाङ्गसिंहसामिनात्स्याः इति एतावत् विवरणं तस्मिन् भाष्ये स्थितं, तस्मिन् भाष्ये वर्तते इति। एवं किल भवन्तः चिन्तयन्तः स्युः किमर्थम् एतावदुच्यमानं वर्तते इति चेत् तदेव अस्माभिः प्रतिपादनीयं किं वर्तते। एतच्च भाष्यविरुद्धं यद् मूले उक्तं। वृत्तिकृता अन्येषां केषाञ्चन मतानि यानि उपस्थापितानि वर्तन्ते, निर्जरसिनः निर्जरसात् इत्यादीनि रूपाणि भवन्ति इति, तत्सर्वं भाष्यविरुद्धं भवति इति यदुच्यमानं वर्तते तस्य अत्र नाम भाष्यविरोधः कथं भवति तदर्थम् एतावत् पर्यन्तम् अस्माभिः यद् ज्ञातं तत् तत्र कारणम् अस्ति। कथं कारणमस्ति तत्तु अग्रे पठित्वा ज्ञास्यते। कथयति निर्जरसिनः निर्जरसात् इति रूपसत्त्वे एतद् भाष्यासङ्गतिः स्पष्टैव इति। निर्जरसिनः निर्जरसात् इति रूपसत्त्वे नाम एतेषां रूपाणां सत्त्वे इमानि अपि रूपाणि यदि भवन्ति इति यदि अङ्गीकुर्मः तर्हि एतद् भाष्य असङ्गतिः नाम एतावत् पर्यन्तम् अस्माभिः भाष्ये टाङ्गसिंहसामिनात्स्याः इति सूत्रविषये ये विचाराः पठिताः तस्य भाष्यस्य असङ्गतिः भवति, सङ्गतिर्न भवति। तर्हि भाष्ये एवं रीत्या ये उपायाः उक्ताः नाम इनादेशः न नादेशः एव वक्तव्यः, अदादेशः न आदादेशः न अदादेशः एव वक्तव्यः, योगविभागः कर्तव्यः, लाघवं भवति इति यद् भाष्ये
उपायाः उक्ताः लाघवाय प्रकारान्तरेण च एत्वस्य एवं खलु रामात् इत्यादीनां च रूपाणां सिद्ध्यर्थं। तर्हि एतेषां सर्वेषामपि उक्तानाम् उपायानां भाष्ये उक्तानाम् उपायानाम् असङ्गतिः स्पष्टैव भवति, स्पष्टा एव अस्ति। भाष्यविरोधः भविष्यति, कुतः तत्र कथयति। अत्र इकारस्य आकारस्य च श्रवणाय इनादेशे इकारोच्चारणावश्यकत्वात् इति। अत्र नाम एतयोः प्रयोगयोः क्व निरजरसिनः निरजरसात्। निरजरसिन इत्यत्र इनादेशः खलु कृतः, निरजरसात् इत्यत्र आदादेशः खलु कृतः वर्तते, कैश्चित् कैश्चित् यद् पूर्वमुक्तम्। अत्र अस्यामेव पङ्क्तौ भाष्यविरोधः अस्ति, पश्यन्तु। अत्रैव च सर्वमपि मन्थनानन्तरं नवनीतभूतः सिद्धान्तः लब्धः वर्तते। क्व अत्र इकारस्य आकारस्य च श्रवणाय, अत्र नाम क्व निरजरसिन इति निरजरसात् अन्यैः यदिदं प्रयोगद्वयम् उक्तं वर्तते। इकारस्य आकारस्य च श्रवणाय इनादेशे इकारोच्चारणावश्यकत्वात्। नाम इनादेशः यः वर्तते, यः कृतः वर्तते टा इत्यस्य स्थाने, तत्र इकारस्य उच्चारणस्य अपेक्षा वर्तते खलु। इकारस्य आकारस्य श्रवणाय इनादेशे इकारोच्चारणस्य आवश्यकत्वात्, एवमेव आदादेशे आकारोच्चारणस्य च आवश्यकत्वात्। नाम इनादेशे सति तत्र इकारस्य उच्चारणमपेक्षितं भविष्यति, आदादेशः कर्तव्यते आकारस्य उच्चारणमपेक्षितं भवति। अनयोः द्वयोः तु प्रत्याख्यानं कृतं भाष्यकारेण। अत्रैव समाधानमस्ति। इन इत्यत्र न इत्येव पठनीयम्। आत् इत्यस्य स्थाने अत् इत्येव आदेशः पठनीयः सूत्रे। योगविभागेन सर्वाणि रूपाणि सर्वं सेत्स्यति इत्युक्तं वा न वा? अनयोः तु खण्डनं कृतम् अस्ति। तर्हि इनादेशः एव नास्ति यदि भाष्यकारमते, आदादेशः एव नास्ति यदि, तर्हि कथं वा निर्जरसिन इत्यत्र इनादेशः साक्षात् श्रूयमाणः वर्तते। निर्जरसात् इत्यत्रापि आसहितः आदादेशः साक्षात् श्रूयमाणः वर्तते। निर्जरसिन इत्यत्र ईसहितः इनादेशः साक्षात् श्रूयमाणः वर्तते। भाष्यकारेण तु सूत्रकारस्य एतौ आदेशौ खण्डितौ, एतस्य स्थाने एतस्य अपेक्षया न इति आदेशं कथयतु, अति इति आदेशं कथयतु, सर्वं सेत्स्यति इत्येव भाष्यकारेण तत्र सिद्धान्तितं वर्तते। परन्तु एते केचन तु इन इति आदेशम् इकारसहितं स्वीकुर्वन्तः सन्ति, आत् इत्यपि आसहितं स्वीकुर्वन्तः सन्ति, अतिथि न स्वीकुर्वन्तः सन्ति, न इति न स्वीकुर्वन्तः सन्ति। अत्रैव विरोधः वर्तते। सम्यक्। अतः एतद् भाष्यविरुद्धं भवति इति। सम्यक्। इतः अग्रे अत्र इतोपि द्वित्राणि प्रामाण्यानि पठनीयानि वर्तन्ते केषाञ्चन मतानां खण्डनाय। तानि वयम् अग्रिमे पाठे पठिष्यामः। एतावत् पर्यन्तं यत् पठितं तद् जागरूकतया बुद्धौ स्थापयेम। अग्रिमः विषयः नूनमेव स्पष्टतां यास्यति। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च भाष्यमतं पुरस्कृत्य अस्माभिः यथा उक्तानां विचाराणां काशिकाग्रन्थे अथवा वृत्तिग्रन्थे अन्यैः उक्तानां विचाराणां यथा निरासः क्रियमाणः वर्तते, तद्वयं श्वस्तनपाठाय बुद्धौ स्थापयामः। इतः अग्रे पठिष्यते। एवञ्च अस्माकं क्रमे अजन्तपुल्लिङ्गप्रकरणस्यास्य 46 एषः पाठः अथवा 46तमः एषः पाठः सम्पन्नतां गतः।
अग्रिमे पाठे पुनः एतमेव विषयं अनुसरन्तः अग्रिमस्य विषयस्यापि अवशिष्टस्य अत्र स्पष्टतां करिष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः।